श्रीसुब्रह्मण्यभुजङ्गम् सदा बालरूपापि विघ्नात्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्ता श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदे द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चेत्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गता मानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धे स्तरङ्गालयं यान्ति तुङ्ग तथैवापदसन्निधौ सेवतां मे इति वोर्मि पङ्क्ति नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूढ सदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमाना पणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन वेद्योतमाना कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्ग स्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्ड निरस्ते भशुण्डान् विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्ड सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगाङ्कायदिस्यु समुद्यन्त एव स्थिताश्चेत्समन्तात् सदा पूर्णबिम्बाकळङ्कैश्च हीना सदा त्वन्मुखाना ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासै सहंसानि चञ्च कटाक्षावली भृङ्गसङ्घ
विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन् दिशो द्वादशस्वीक्षणेषु मयीषत्कटाक्षसकृत्पातितश्चे भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षट्था जपन्मन्त्रमीशो मुदा जेघतेयान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसत्कण्डभागः कटौ पीतवासाकरे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्त्रान् प्रसार्य वयत्यादराच्छङ्करे मातुरं कात् समुत्पद्यतातं श्रयन्तं कुमारं हराश्लेष्टगात्रं भजे बालमूर्तिम् कुमारे ससूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दान्पजाकान्तभक्तातिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसन्ध्ये विचेष्टे कफोत्कारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं त्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपादहच्छेन्धिभिन्धेति मां तर्जयत्सु मयूरं समारोह्य माभैरिति त्वं पुरशक्तिपाणेर्ममायाहि शीघ्रम् प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकः सिंहवक्त्रस्य दैत्यः ममान्तःहृदि स्थं मनः क्लेशमेकं नाहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिन्द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयास प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशिस्कन्दमूर्ते श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावा मुनीनामुताहो नृणां भक्तिभाजमभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्त स्तुवन्तो भवन्तं स्मरन्त
पुत्रश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणोदं शकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश नमः केकिनेशक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेशसूनो भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायुज्यमन्तेन रसः इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतो श्रीसुब्रह्मण्यभुजङ्ग